శ్రీమన్నారాయణీయం ముప్పాం దశకం చరితం वैवस्वदाख्यमनुपुत्रनभागजात नाभागनामकनरेन्द्रसुतोम्बरीष सप्तार्णवावृतमहीदयित्वापि रेमे त्वत्सङ्गिषु त्वयि च भक्तमनाः सदैव त्वत्प्रीदये सकलमेव वित्वन्वतोस्य भक्त्यैवदेव न चिरादभृथाः प्रसादं येनास्य याजनमृतेऽप्यभिरक्षणार्थं चक्रं भवान् प्रविततारसहस्रधारम् सद्वादशी व्रतमथो भवदर्चनार्थं वर्षं दधौ मधुवन्ये यमुनोपकण्ठे पत्न्या समं सुमनसामगतिं वितन्वन् पूजां द्विजेषु विसृजन् पशुषष्टिकोटिं तत्राथ पारणदिनेय भवदर्चनां दे मुनिना भवनं प्रपेदे भोक्तुम् मृतश्च स नृपेण परार्तिशील मन्दं जगाम यमुनां नियमान् विधास्यन् राज्ञाथ पारणमुहूर्तसमाप्तिखेदाल् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदथ दिव्यदृशाविजानन् विजानन् क्षिप्यं क्रुधो धृतजट वितता न तामसिधरां कृत्यामसिधरां भुवनन्दगन्धीम् अग्रे क्ष्य नृपतिर्नपदाच्चकम्बेय त्वत् भक्तबाधमभिवीक्ष्य सुदर्शनं ते कृत्यानलं शलभयन् मुनिमन्वधावि धावन् अशेषभुवनेषुभिया स पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्जम् कः कालचक्रमदिलङ्घयदीत्यपास्तः शर्वं ययो स च भवन्दमवन्दतैव भूयो भवन्निलयमेत्यमुनिं न मन्दं प्रोजय भवानहमृषेय ननु भक्तदासः ज्ञानम् तपश्च विनयान्विदमेव मान्यम् याह्यं ह्यम्बरीषपदमेव भजेति भूमन् तावत् समेत्य मुनिना स गृहीतपाद्वा राजापसृत्य चक्रे गते य मुनिरदादखिलाशिषोऽस्मि त्वत्भक्तिमागसि कृतेऽपि कृपा जशंसन् राजा प्रतीक्ष्य मुनिम् एकसमामनश्वान् सम्भोज्य साधु तमृषिम् विसृजन् प्रसन्नम् भुक्त्वा स्वयं त्वयि ततोोऽपि दृढं रतोऽभूल् सायुज्यमापच समा पवणेश पायाः